हर हर महादेव, जय श्री राम। आज हम दुर्गा सप्तशती के द्वितीय अध्याय का पाठ करेंगे। चलिए वीडियो को ज़्यादा देर ना करते हुए शुरू करते हैं। यहाँ पर विनियोग करना है। विनियोग के लिए सीधे हाथ में जल लेना है। ओम मध्यम चरित्रस्य विष्णुर्षिः महालक्ष्मीर्देवता उष्णिच्छन्दः शाकम्भरी शक्तिः दुर्गा बीजां वायुस्तत्त्वां यजुर्वेदस्वरूपां श्री महालक्ष्मी प्रीत्यर्थां मध्यम चरित्र पाठे विनियोगः। आपको यहाँ पर जपे विनियोगः नहीं बोलना है, पाठे विनियोगः बोलना है। हाथ जोड़ करके माँ भगवती का ध्यान करना है। अच्छा, मैंने पहले वीडियो में बताया था कि पहला अध्याय महाकाली, दूसरा अध्याय महालक्ष्मी और पंचम अध्याय महासरस्वती, ये तीन हैं। इन तीनों में ही विनियोग किया जाता है। ध्यान तो सभी अध्यायों में है, लेकिन इनमें विशेष कर करके पहले अध्याय में महाकाली का, दूसरे अध्याय में महालक्ष्मी का और पांचवें अध्याय में माँ सरस्वती का ध्यान किया जाता है। तो यहाँ पर हम महालक्ष्मी का ध्यान करेंगे इस मंत्र को, इस श्लोक को बोलते हुए। ओम अक्षास्त्रक परशुंगदेशु कुलिशम पद्मं धनुष्कुंडिकां दंडं शक्तिमसिं च चर्मजलजं घंटां सुराभाजनां शूलां पाशसुदर्शने च दधतीं हस्तये प्रसन्नाननां सेवे शैरिभमर्दिनीमिह महालक्ष्मीं सरोजस्थिताम्। ओम अक्षास्त्रकपरशुंगदेशु कुलिशां पद्मं धनुष्कुंडिकां दंडं शक्तिमसिं च चर्मजलजां घंटां सुराभाजनां शूलां पाशसुदर्शने च दधतीं हस्तये प्रसन्नाननां सेवे शैरिभमर्दिनीमिह महालक्ष्मीं सरोजस्थितां लक्ष्मीं सरोजस्थिताम्। ओम ह्रीं ऋषुर्वाच देवासुरमभूद्युद्धं पूर्णमब्धशतं पुरा। देवासुरमभूद्युद्धं पूर्णमब्धशतं पुरा। महिषे सुराणामधिपे देवानां च पुरन्दरे। महिषे सुराणामधिपे देवानां च पुरन्दरे। तत्रासुरैर्महावीर्यैर्देवसैन्यं पराजितां। तत्रासुरैर्महावीर्यैर्देवसैन्यं पराजितां। जित्वा च सकलान् देवा निन्द्रो भून्महिषासुरः। ततः पराजिता देवाः पद्मयोनिं प्रजापतिं पुरस्कृत्य गतास्तत्र यत्रेष गरुडध्वजो। यथावृत्तं तयोस्तद्वन् महिषासुरचेष्टितां। यथावृत्तं तयोस्तद्वन् महिषासुरचेष्टितां। त्रिदशाः कथयामासुर्देवा भीभवविस्तरां। त्रिदशाः कथयामासुर्देवा भीभवविस्तरां। सूर्येन्द्राग्निलेन्दूनां यमस्य वरुणस्य च अन्येषां चाधिकारांश स्वयमेवाधितिष्ठते। स्वर्गान् निराकृताः सर्वे तेन देवगणा भुवि विचरन्ति यथा मर्त्या महिषेण दुरात्मना। एतद्वहा कथितं सर्व ममरारी विचेष्टितां। शरणं वहा प्रपन्नास्मो वधस्तस्य विचिन्त्यतां। शरणं वहा प्रपन्नास्मो वधस्तस्य विचिन्त्यताम्। इत्थं निशम्य देवानां वचांसि मधुसूदना। इत्थं निशम्य देवानां वचांसि मधुसूदनः
चकारकोपं शम्भुश्च भ्रुकुटिकुटिलाननौ ततोऽतिकोपपूर्णस्य चक्रिणो वदनात्ततः निश्चक्राम महत्तेजो ब्रह्मणा शङ्करस्य च अन्येषाञ्चैव देवानां शक्रादीनां शरीरतः निर्गतं सुमहत्तेजस् तच्चैक्यं समगच्छत अतीव तेजसः कूटां ज्वलन्तमिव पर्वतां ददृशुस्ते सुरास्तत्र ज्वालाव्याप्तदिगन्तराम् अतुलं तत्र तत्तेजः सर्वदेव शरीरजाम् एकस्थं तद्भून्नारी व्याप्तलोकत्रयं तुषा यद्भूच्छाम्भवं तेजस्तेनाजायत तन्मुखम् यद्भूच्छाम्भवं तेजस्तेनाजायत तन्मुखं तेनाजायत तन्मुखं याम्येन चाभवन् केशा बाहवो विष्णुतेजसा सौम्येनस्तनयोर्युग्मं मध्यं चैन्द्रेण चाभवत् सौम्येनस्तनयोर्युग्मं मध्यं चैन्द्रेण चाभवत् वारुणेन च जङ्घोरु नितम्बस्तेजसा भुवः ब्रह्मणस्तेजसा पादौ तदङ्गुल्योर्कतेजसा वसूनां च कराङ्गुल्यः कौबेरेण च नासिका तस्यास्तु दन्ताः सम्भूताः प्रजापत्येन तेजसा नयनत्रितयं जज्ञे तथा पावकतेजसा भ्रुवौ च सन्धियोस्तेजः श्रवणावनिलस्य च भ्रुवौ च सन्धियोस्तेजः श्रवणावनिलस्य च अन्येषां चैव देवानां सम्भवस्तेजसां शिवा तथा समस्तदेवानां तेजोराशिसमुद्भवां तां विलोक्य मुदं प्रापु रमरा महिषार्दिताः शूलं विनिष्कृष्य ददौ तस्यै पिनाकधृक् चक्रं च दत्तवान् कृष्णः समुत्पाद्य स्वचक्रतः शङ्खं च वरुणः शक्तिं ददौ तस्यै हुताशनः मारुतो दत्तवांश्चापं बाणपूर्णे तथेषुधे वज्रमिन्द्रः समुत्पाद्य कुलिसादमराधिपः ददौ तस्यै सहस्राक्षो घण्टामैरावताद् गजात् कालदण्डाद्यमोदण्डं पाशं चाम्बुपतिर्ददौ प्रजापतिश्चाक्षमालां ददौ ब्रह्माकमण्डलुं समस्तरोमकूपेषु निजरश्मीन् दिवाकरः
कालश्च दत्तवान् खड्गां तस्याश्चर्म च निर्मलां क्षीरोदश्चामलं हार मजरे च तथाम्बरे चूडामणिं तथा दिव्यं कुण्डले कटकानि च अर्धचन्द्रं तथा शुभ्रं केयूरान् सर्वबाहुषु अर्धचन्द्रं तथा शुभ्रं केयूरान् सर्वबाहुषु नूपुरौ विमलौ तद्वद् ग्रैवेयकमनुत्तमां अङ्गुलीयकरत्नानि समस्तास्वङ्गुलीषु च विश्वकर्मा ददौ तस्यै परशुं चाति निर्मलाम् अस्त्राण्यनेकरूपाणि तथा भेद्यं च दंशनाम् अम्लान् पङ्कजां मालां शिरस्यूरसि चापराम् अददजलधिस्तस्यै पङ्कजं चातिशोभनाम् हिमवानवाहनं सिंहं रत्नानि विविधानि च ददाव शून्यं सुरया पानपात्रं धनाधिपः शेषश्च सर्वनागेषु महामणिविभूषितां नागहारं ददौ तस्यै दत्ते यः पृथिवीमिमाम् अन्यैरपि सुरैर्देवी भूषणैरायुधैस्तथा सम्मानिता ननादोच्चैः साट्टहासं मुहुर्मुहुः तस्यानादेन घोरेण कृत्स्नमापूरितं नभः अमायताति महता प्रतिशब्दो महानुभूत चुक्षुभुः सकलालोकाः समुद्राश्च च कंपिरे चचाल वसुधाचेलुः सकलाश्च महीधराः जयति देवाश्च मुदा तामूचुः सिंहवाहिनीं तुष्टुवुर्मुनयश्चैनां भक्तिनम्रात्ममूर्तयः दृष्ट्वा समस्तं संक्षुब्धं त्रैलोक्यमरारयः सन्नद्धाखिलसैन्यास्ते समुत्तस्थुरुदायुधाः सन्नद्धाखिलसैन्यास्ते समुत्तस्थुरुदायुधाः आह किमेतदिति क्रोधा दाभास्य महिषासुरः अभ्यधावत तं शब्दमशेषैरसुरैर्वृतः सददर्श ततो देवीं व्याप्तलोकत्रियां तुषा पादाक्रान्त्यानतभुवं किरीटोल्लिखिताम्बरां क्षोभिताशेषपातालां धनुर्ज्यानिः सुनेन तां दिशो भुजसहस्रेण समन्ताद्व्याप्य संस्थिता
दिशो भुजसहस्रेण समन्तात् व्याप्य संस्थिता तथा प्रवर्ते युद्धं तया देव्या सुरद्विषां तया देव्या सुरद्विषां शस्त्रास्त्रैर्बहुधा मुक्तैः रादीपितदिगन्तराम् महिषासुरसेनानीश्चिक्षुराख्यो महासुरः महिषासुरसेनानीश्चिक्षुराख्यो महासुरः युयुधे चामरश्चान्यैश्चतुरङ्गबलान्वितः युयुधे चामरश्चान्यैश्चतुरङ्गबलान्वितः रथानामयुतैः षड्भिः रुद्रग्राख्यो महासुरः रथानामयुतैः षड्भिः रुद्रग्राख्यो महासुरः अयुध्यतायुतानां च सहस्रेण महाहनुः अयुध्यतायुतानां च सहस्रेण महाहनुः पंचाशद्भिश्च नियुतै रसिलोमा महासुरः पंचाशद्भिश्च नियुतै रसिलोमा महासुरः अयुतानां शतैः षड्भिर् बाष्कलो युयुधे रणे गजबाजिसहस्रौघै रनेकैः परिवारितः वृतो रथानां कोट्या च युद्धे तस्मिन्नयुध्यत बिडालाख्यो युतानां च पंचाशद्भिर्धायुतैः युयुधे संयुगे तत्र रथानां परिवारितः अन्ये च तत्रायुतुषो रथनागहयैर्वृताः युयुधु संयुगे देव्या सह तत्र महासुराः कोटिकोटिसहस्रैस्तु रथानां दन्तिनां तथा हयानां च वृतो युद्धे तत्राभून्महिषासुरः तोमरैर्भिन्दिपालैश्च शक्तिभिर्मुसलैस्तथा हयानां च वृतो युद्धे तत्राभून्महिषासुरः तोमरैर्भिन्दिपालैश्च शक्तिभिर्मुसलैस्तथा युयुधु संयुगे देव्या खड्गैः परशुपट्टिशैः केचिच्च चिक्षुपुः शक्तिः केचिच्च केचित् पाशांस्तथा परे युयुधु संयुगे देव्या खड्गैः परशुपट्टिशैः केचिच्च चिक्षुपुः शक्तिः केचित् पाशांस्तथा परे देवीं खड्गप्रहारैस्तु ते तां हन्तुं प्रचक्रमुः सापि देवी ततस्तानि शस्त्राण्यस्त्राणि चण्डिका लीलयैव प्रचिच्छेद निजशस्त्रास्त्रवर्षिणी अनायस्तानना देवी स्तूयमाना सुरर्षिभिः मुमोचासुरदेहेषु शस्त्राण्यस्त्राणि चेश्वरी सोऽपि क्रुद्धो धृतशठो देव्यावाहनकेसरी चचारासुरसैन्येषु वनेषु विवहुतासनः निःश्वासान् मुमुचेयांश्च युध्यमाना रणेम्बिका चचारासुरसैन्येषु वनेषु विवहुतासनः
त एव सद्ध्या सम्भूता त एव सद्ध्या सम्भूता गणाः शतसहस्रशः गणाः शतसहस्रशः त एव सद्ध्या सम्भूता गणाः शतसहस्रशः युयुधुस्ते परशुभिर्भिन्दिपालासि पट्टिशयैः युयुधुस्ते परशुभिर्भिन्दिपालासि पट्टिशयैः नाशयन्तो सुरगणान् देवी शक्त्युपब्रह्मिताः देवी शक्त्युपब्रह्मिताः नाशयन्तो सुरगणान् देवी शक्त्युपब्रह्मिताः अवादयन्त पटहान् गणाः शङ्खास्तथा परे अवादयन्त पटहान् गणाः शङ्खास्तथा परे मृदङ्गाश्च तथैवान्ये तस्मिन् युद्धमहोत्सवे ततो देवी त्रिशूलेन गदया शक्तिवृष्टिभिः ततो देवी त्रिशूलेन गदया शक्तिवृष्टिभिः खड्गादिभिश्च शतशो निजघान महासुरान् खड्गादिभिश्च शतशो निजघान महासुरान् पातयामास चैवान्यान् घण्टास्वनविमोहितान् पातयामास चैवान्यान् घण्टास्वनविमोहितान् असुरान् भुवि पाशेन बद्ध्वा चान्यान् कर्षयत् असुरान् भुवि पाशेन बद्ध्वा चान्यान् कर्षयत् केचिद्दुधा कृतास्तीक्ष्णैः खड्गपातैस्तथा वरे विपोथिता निपातेन गदया भुविशेरते विपोथिता निपातेन गदया भुविशेरते वेमुश्च केचिद्रुधिरं मुसलेन भृसंहताः वेमुश्च केचिद्रुधिरं मुसलेन भृसंहताः केचिन्निपतिता भूमौ भिन्नाः शूलेन वक्षते निरन्तराः सरौघेण कृताः केचिद्रणाजिरे सेनानुकारिणः प्राणान् मुमुचुस्त्रिदशार्दनाः केषाञ्चिद् बाहवश्छिन्नास् छिन्नग्रीवास्तथा परे केषाञ्चिद् बाहवश्छिन्नास् छिन्नग्रीवास्तथा परे शिरांसि पेतुरन्येषा मन्ये मध्ये विदारिताः शिरांसि पेतुरन्येषा मन्ये मध्ये विदारिताः विच्छिन्नजङ्घास्त्वपरे पेतुरुर्व्यां महासुराः पेतुरुर्व्यां महासुराः एकवाहवक्षीचरणाः केचिदेव्या दुधाकृताः छिन्नेऽपि चान्ये शिरसि पतिताः पुनरुत्थिताः कबन्धा युयुधुर्देव्या गृहीतपरमायुधाः ननृतुश्चापरे तत्र युद्धे तूर्यलयाश्रिताः कबन्धाश्छिन्नशिरसः खड्गशक्तिरिष्टिपाणयः कबन्धाश्छिन्नशिरसः खड्गशक्तिरिष्टिपाणयः तिष्ठेति भासन्तो देवी मन्ये महासुराः पातितैरथनागास्वै रसुरैश्च वसुन्धरा
अगम्या सा भवत्तत्र यत्राभुस्समहारणः अगम्या सा भवत्तत्र यत्राभुस्समहारणः शोणितौघा महानद्या शोणितौघा महानद्या सद्यस्तत्र प्रशुश्रुवुः मध्ये चासुरसैन्यस्य वारणासुरवाजिनां क्षणेन तन्महासैन्यमसुराणां तथाम्बिका ऋण्येक्षयं यथावह्निः तृणदारो महाचयां स च सिंहो महानाद मुत्सृजन्धुतकेसरः शरीरेभ्यो मरारीणा मसूनिव विचिन्वते स च सिंहो महानाद मुत्सृजन्धुतकेसरः शरीरेभ्यो मरारीणा मसूनिव विचिन्वते देव्या गणैश्च तैस्तत्र कृतं युद्धं महासुरैः यथैषां तुतुसुरदेवाः पुष्पवृष्टिमुचो दिवे देव्या गणैश्च तैस्तत्र कृतं युद्धं महासुरैः यथैषां तुतुसुरदेवाः पुष्पवृष्टिमुचो दिवे। ओम जय जय मार्कंडेय पुराणे सावर्णिके मनवंतरे देवी माहात्म्ये द्वितीयोत्सव श्री जगदम्बायै अर्पणमस्तु। हर हर महादेव, जय श्री राम। पाठ पूरा होता है और कल हम दुर्गा सप्तशती के तृतीय अध्याय का ही पाठ करेंगे। तब तक के लिए सभी को हर हर महादेव, जय श्री राम।